सर्वेभ्यो नमस्काराः। सुप्रभातं च। वासुदेव सुतं देवं कंसचारूणमर्दनम् देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुम्। अयं कार्यक्रमः यथा महेन्द्र महोदयेन उक्तमेव अद्य जन्माष्टम्याः उपलक्ष्ये इदं कार्यक्रमाः समायोज्यते। यथा भवन्तः जानन्ति वयं सर्वे ऑनलाइन सरल संस्कृत संभाषण कक्षायां पठामः। अस्यां कक्षायां विविधाः कार्यक्रमाः भवन्ति। यथा अस्माकं प्रेरणासत्रं भवति प्रतिमासे, पुनश्च कक्षाः भवन्ति। मध्ये मध्ये वयं बहु कार्यक्रमान् आयोजयामः इत्युक्ते यदा कदा छात्राणां जिज्ञासा भवति तदनिमित्तमपि वयं एकं कार्यक्रमं कुर्मः। मध्ये मध्ये ये केऽपि राष्ट्रीय उत्सवाः अथवा सामाजिक उत्सवाः आगच्छन्ति तेषाम् उत्सवानां वयं चर्चामपि कुर्मः। अतः अद्य अस्मिन् कार्यक्रमे भवतां सर्वेषाम् अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। यथा वयं जानीमः एव कस्यचित् कार्यक्रमस्य शुभारम्भनिमित्तं सर्वप्रथमं वयं देवस्य नाम स्मरणं कुर्मः। अतः अस्य कार्यक्रमस्य शुभारम्भः सरस्वती वन्दनया भविष्यति। अहं सरस्वती वन्दना निमित्तं सुमति भगिनीम् आह्वयामि। भगिनी आगच्छतु, सरस्वती वन्दनां प्रस्तौतु इति। सुमति भगिनी। नमो महोदय। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारपहाम् हस्ते स्फाटिका मालिकां विदगतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदाम् बुद्धिप्रदां शारदां। नमो महोदय सर्वेभ्यः। बहुशः धन्यवादाः भगिनी। अधुना वयम् अस्माकं संस्थानस्य विषये वयं सर्वे जानीमः एव, तथापि संस्थानस्य गाथां गातुम् अहं प्रिय महोदयाम् आह्वयामि। आगच्छन्तु, संस्थानगीतिकां प्रस्तौतु इति। प्रिय महोदय। प्रिया श्रीवास्तव। प्रिया वा? अस्तु, प्रिया भगिनी आगच्छन्तु। श्रुतिसारभारविचारहारं ग्राहयत् प्रतिपलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषिमुनिमहापुरुषादिभूषितसंस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्
वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरं भवभूतिपञ्चमवेद भारत भाव भावनचन्दिरं कवि कालिदास कलाकलापं दर्शयत् कवि संश्रितं संस्थानमेतजयतु भुवि उत्तर प्रदेश चमद्भुतम् प्राकृत्वकवित्वविकासकं मृदुपालिकाव्यविभावकं पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकं भाषाप्रसारणधर्मलीनमलौकिकं बुधभावितं संस्थानमेतजयतु भुवि उत्तर प्रदेश चमद्भुतम् योगप्रयोग पुरोहितादिसुराष्ट्रवैभवरक्षकं निद्रानिमीलितचक्षुषां द्रुतमेव नेत्रविमोचकं साहित्यदर्शनमूलभित्तिनवीनकविगुणशोधकं संस्थानमेतजयतु भुवि उत्तर प्रदेश चमद्भुतं संस्थानमेतजयतु भुवि उत्तर प्रदेश चमद्भुतम्। धन्यवादः महोदय। धन्यवादाः भगिन्यै सुमधुरं संस्थानगीतिकां गीतवत्यै भगिन्यै भूरिशः धन्यवादाः साधुवादाः च। अस्मिन्नेव क्रमे यथा वयं जानीमः अत्र ये केऽपि सर्वे आगताः सन्ति ते सर्वे अस्माकं बन्धुबान्धवश्च इत्युक्ते अतिथितुल्या एव, किन्तु ये केऽपि सर्वे ज्येष्ठाः पुनः अनुजः भगिन्यः भ्रातरः सर्वे ये केऽपि उपस्थिताः सर्वे अस्माकम् अतिथितुल्या सन्ति। अतः एतेषां सर्वेषां वाचिकं स्वागतं कर्तुम् अहम् अस्माकं भगिनी प्रशिक्षिका दीपमालां भगिनीम् आह्वयामि। आगच्छन्तु, सर्वेषां वाचिकं स्वागतं आम् वदतु। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयो विनाशाय श्रीकृष्णाय वयं नुमः। सर्वेभ्यः नमो नमः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन श्रीकृष्ण जन्माष्टम्याः उपलक्ष्ये आयोजिताः विविधाः प्रतियोगिताः समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषां हार्दं स्वागतम् अभिनन्दनं च। अद्य अस्माकं सौभाग्यं यत् कश्चित् समुपासिका एवं अस्माकं संस्थानस्य प्रशिक्षिका डॉक्टर श्वेता वर्णवाल महोदया अस्मन् मध्ये विराजमानाः सन्ति। तासां महोदयानाम् अहं सर्वेषां पक्षतः एवं अस्य कार्यक्रमस्य मुख्य निर्णायिकाभ्यः डॉक्टर श्वेता वर्णवाल महोदयाभ्यः सर्वेषां पक्षतः वाक्पुष्पैः हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्रस्य प्रेरणादायकानाम् अस्मत् संरक्षकानां मान्य निर्देशिकानां श्रीमन्तः श्री विनय श्रीवास्तव महोदयानां हार्दं स्वागतम् अभिनन्दनं च करोमि। संस्थानेन सञ्चालितायाः समस्त सम्भाषण योजनानां ये पर्यवेक्षकं करोति तस्मै योजना सर्वेक्षकेभ्यः श्री भगवान सिंह महोदयेभ्यः हार्दं स्वागतम् अभिनन्दनं च करोमि। समग्र प्रशिक्षणं यस्य नेतृत्वे सम्यक्तया सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीष्ट कुमार मिश्र महाभागेभ्यः
महाभागानां कृते हार्दं स्वागतम् अभिनन्दनं च करोमि। योजनायाः समन्वयने, कक्षा प्रबन्धने, प्रशिक्षक प्रबन्धने च निरन्तरं तत्पराणां प्रशिक्षिका समन्वयकेषु श्री धीरज मैथाणी महोदयानां हार्दं स्वागतम् अभिनन्दनं च करोमि। तत्समये एव अस्मत् साहाय्यं निरन्तरं कुर्वतो समन्वयको दिव्यरञ्जन एवं श्री राधा शर्मा इत्यनयोः सत्र संचालकानाम् अनीता महोदया, मीना महोदया, विष्णु पाठक महोदया, पुनः महेन्द्र मिश्र महोदयस्य इत्येषां संस्थानस्य आत्मीय प्रशिक्षक बान्धवानां कृते हार्दं स्वागतम् अभिनन्दनं च करोमि। अस्य कार्यक्रमे मङ्गलाचरणे, संस्थान गीतिका प्रतिभा प्रदर्शने इति एतेषु भागग्रहणं ये करिष्यन्ति तेषां शिक्षार्थीनाम् अत्र उपस्थितानां योजनायाः अस्याः प्राणभूतानां शिक्षार्थीनाम् अन्येषां सामाजिकानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। सादरं तावद् अभिनन्दनानि वन्दनानि च। अस्तु, धन्यवादः। नमो नमः। सर्वेषां स्वागतं कृत्वत्यै भगिन्यै भूरिशः धन्यवादाः। इदानीं यथा वयं जानीमः, अस्मिन् कार्यक्रमे विभिन्नाः प्रतियोगिताः भविष्यन्ति। तासु याः प्रतियोगिताः भविष्यन्ति, अहं तासाम् एकवारं पुनः स्मारणं सर्वेषां कारयामि। यथा प्रथमा प्रतियोगिता अस्ति श्लोक गायन प्रतियोगिता। श्रीमद् भगवद्गीता आधारितं श्लोकाः भविष्यन्ति। पुनश्च द्वितीया प्रतियोगिता अस्ति संस्कृतगीत गायन प्रतियोगिताः। अनन्तरं तृतीया प्रतियोगिता अस्ति संस्कृत भाषण प्रतियोगिता। पुनश्च चतुर्थी प्रतियोगिता अस्ति हास्यकणिका। एतासु प्रतियोगितासु ये केऽपि प्रतिभागं गृहीतवन्तः, इदानीं तेषां वयम् आवाहनं करिष्यामः। कृपया सर्वे ध्यानेन स्वनाम श्रुत्वा आगच्छन्तु, यथा वयं नाम उच्चारयामः। पुनश्च यः प्रतिभागी यस्य प्रशिक्षकस्य कक्षायां पठति, अहं सर्वप्रथमं तमेव प्रशिक्षकम् आह्वयामि। सः आगत्य स्वछात्रान् आह्वयति। अतः सर्वप्रथमम् अहम् अनीता भगिनीम् आह्वयामि। भगिनी आगच्छतु, स्वछात्रान् नामानि वदन्तु। अनीता भगिनी। धन्यवादाः भगिनी। अस्तु, अहं अस्तु, गीतनिमित्तम् रञ्जु कुमारी भगिनीं निवेदयामि। कृपया आगत्य स्वगीतं प्रस्तौतु। गिरधारी कुंज बिहारी में सखी मुग्धम मनोज हारे रे, मुरली मधुर स्वर वादनया। गिरधारी कुंज बिहारी में सखी मुग्धम मनोज हारे रे, मुरली मधुर स्वर वादनया। अनुदिन सेति समेति निकुंजे पश्यति सुस्मतिशाली। अनुदिन सेति समेति निकुंजे पश्यति सुस्मतिशाली। अंचति आलि कदापि दिगन्ते अंगलिना वनमाली। सखी रे अंगलिना वनमाली। ब्रज नारी हृदय बिहारी में सखी मुग्धम मनोज हारे रे, मुरली मधुर स्वर वादनया। ब्रज नारी हृदय बिहारी में सखी मुग्धम मनोज हारे रे, मुरली मधुर स्वर वादनया। मधुर मधुर मुरली मृदु वादन, मौलि स्वभाव दिगन्तः। मधुर मधुर मुरली मृदु
विशति वह्रिदन्तः सखि रे मनु विशति वह्रिदन्तः परिहासे गोकुलवासी में सखी मुग्ध मनोजहार रे मुरली मधुर स्वर वादनया परिहासे गोकुलवासी में सखी मुग्ध मनोजहार रे मुरली मधुर स्वर वादनया छन छन धावति वदनं लुभावती यशोदा माखन लाला छन छन धावति वदनं लुभावती यशोदा माखन लाला तमकति द्वितीय चोरावती दधिया अति प्रसन्नम ब्रजलाला सखी रे अति प्रसन्न ब्रजलाला मुकुटवासी ब्रजवासी में सखी मुग्ध मनोजहार रे मुरली मधुर स्वर वादनया मुकुटवासी ब्रजवासी में सखी मुग्ध मनोजहार रे मुरली मधुर स्वर वादनया गिरधारी कुंज बिहारी में सखी मुग्ध मनोजहार रे मुरली मधुर स्वर वादनया मुरली मधुर स्वर वादनया मुरली मधुर स्वर वादनया। धन्यवाद महोदय। समाधानं संस्कृतं सर्वेषु जीवनेषु संस्कृतभाषायाः अप्रा अस्ति सत्यादेवी सत्यादेवी कृपया आगत्य स्वगीतं प्रस्तौतु। सर्वेभ्यो नमो नमः। मम नाम सत्या। अहं श्रीकृष्णाष्टकं प्रस्तौमि। भजे व्रजैकमण्डनं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं भजे व्रजैकमण्डनं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपिच्छगुच्छमस्तकं सुनादुवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरं नमामि कृष्णनागरं मनोजगर्वमोचनं विशाललोललोचनं विधूतगोपशोचनं नमामि पद्मलोचनं मनोजगर्वमोचनं विशाललोललोचनं विधूतगोपशोचनं नमामि पद्मलोचनं करारविन्दभोधरं स्मितावलोकसुन्दरं महेन्द्रमानदारणं नमामि कृष्णवारणं नमामि कृष्णवारणं कदम्बसूनकुण्डलं सुचारुगण्डमण्डलं व्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभं कदम्बसूनकुण्डलं सुचारुगण्डमण्डलं व्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया सगोपया सनन्दया युतं सुखैकदायकं नमामि गोपनायकं नमामि गोपनायकं सदैव पादपङ्कजं मदीयमानसे निजं दधानमुक्तमालकं नमामि नन्दबालकं सदैव पादपङ्कजं मदीयमानसे निजं दधानमुक्तमालकं नमामि नन्दबालकं
समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसं नमामि नन्दलालसं नमामि नन्दलालसम्। संजीवनी भगिनी निवेद्यन्ते। ध्वनि सम्यक् आयति वा? आम्, नमो नमः, सर्वेभ्यो नमो नमः। मम नाम संजीवनी गोरे, अहम् अनिता महोदयायाः कक्षायाः छात्रा अस्मि। श्रीकृष्ण जन्माष्टम्याः सर्वेषां कृते बहव्यः हार्दिके शुभाशयाः। सर्वसमस्या समाधाने संस्कृतं परमाऔषधि। एषा भाषा भारतस्य मूलभाषा, प्राचीनतमा भाषा च अस्ति। एषा भाषा भारतदेशेन सह नेपालदेशे अपि भाष्यते। संस्कृतभाषायाः इतिहासः अतीव पुरातनः। सा हिन्दू यूरोपीय भाषापरिवारस्य एका शाखा अस्ति। अस्माकं चत्वारः वेदाः, ऋग्वेदः, सामवेदः, अथर्ववेदः, यजुर्वेदः सर्वेपि संस्कृते एव लिखिताः। संस्कृतभाषा भारतस्य एका शास्त्रीयभाषा अपि अभिज्ञायते। तस्याः गणना भारतीयसंविधानस्य 8मे अनुसूच्यां सम्मिलिता अस्ति। महर्षिपाणिनिना रचिता अष्टाध्यायीनां व्याकरण महाग्रन्थः अतीव महत्वपूर्णः ग्रन्थः अस्ति। एषः प्रायः 5मे शताब्दे ईशापूर्वे लिखितः। संस्कृते अस्माकं भारतीयसंस्कृतिः, धर्मः, आध्यात्मः, साहित्यं, दर्शनशास्त्रं, विज्ञानशास्त्रं, खगोलशास्त्रं, गणितशास्त्रम् इत्यादयः च सन्ति। आधुनिके जगति संगणके अपि संस्कृतभाषा उपयुक्ता इति मन्यते। संस्कृतभाषायाः महत्त्वं न केवलं भारतदेशे अपि तु जगति सर्वत्र विद्वद्भ्यः अनुसन्धानकर्तृभ्यः च अस्ति। यत्र संस्कृतं तत्र संस्कृतिः। संस्कृतमातरं नमामि, नमामि संस्कृतमातरम्। जयतु संस्कृतं, जयतु भारतं। धन्यवादः। नमो नमः। धन्यवादः। इदानीं श्लोकवाचननिमित्तम् अहं विद्यानन्वार् महोदयेन एकनिमेषं लिस्ट् पश्यामि। अस्तु, अरुन्धती भगिनीं निवेदयामि, कृपया आगत्य श्लोकवाचनं करोतु। अरुन्धती भगिनी। सर्वेभ्यो नमो नमः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 12अध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्दिश्वम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवम्। सन्न्यम् इन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः।
क्लेशोऽधिकतरस्तेषाम् अव्यक्तसक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्विरवप्यते। नमो नमः महोदय। अग्रे चलामः भगिनी, तावत् कालः नास्ति। इदानीम् अस्मिन् एव क्रमे अहं अरे एका इतोपि अस्ति विद्यानन्वार, सा एका एव एकाकी विद्यानन्वार महोदय। हा, आं महोदय। श्रीमद् अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मनाधत्स्व मयि बुद्धिं निवेशय। जी भगिनी त्रयः श्लोकाः वक्तव्याः, अतः तावदेव। धन्यवादाः। इदानीं वयम् एक निमिष, अलका भगिन्याः विनोदकणिका अस्ति, लघु एव अस्ति, तदनन्तरम् अन्यः। हरि ओम, नमो नमः सर्वेभ्यः। मम नाम अलका देवतरसे। अहम् अनिता महोदयायाः कक्षायाः छात्रा अस्मि। अहम् एक हास्यकनिका सादरयामि। एका स्त्री एकं वृषभं लप्सिकां पूलिकां च खादयति स्म। तत्र स्थितः एकः सज्जनः संशयं कृतवान्, सम्भवतः इयं स्त्री वृषभं धेनुः चेतति। तदा सज्जनः कथयति, भगिनी अयं तु वृषभः अस्ति, धेनुः नास्ति। यत् भवती इयं पुलिका खादयति। अयं वृषभः च नित्यं ग्रामे 3-4 जनान् शृङ्गेन आघातं कृत्वा अस्थिः त्रोटयति। महिला वदति, बन्धो अहं जानामि यत् अयं वृषभः अस्ति, परन्तु भवान् न जानाति यत् महिला मम पतिः अस्ति, चिकित्सकः अस्ति। तस्य चिकित्सालयः अनेन वृषभेन एव चलति। धन्यवाद। जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः भगिनी, बहुशः धन्यवादाः, साधुवादाः च। अस्मिन्नेव क्रमे वयं दीपमाला भगिनीम् आह्वयामि। भगिनी आगच्छतु, स्वछात्रान् प्रस्तौतु।
दीपमाला भगिनी। आम धन्यवाद महोदय। तो संस्कृत गीताय गीताय अहम शिवम ढोंडियाल महोदयं निवेदयामि। कृपया शिवम महोदय आगत्य संस्कृत गीतं प्रस्तौति इति। शिवम ढोंडियाल महोदय। सर्वेभ्यः नमो नमः। सादरं प्रणमामि। सागरं सागरीयं नमामो वयं काननं काननीयं नमामो वयं पावनं पावनीयं नमामो वयं भारतं भारतीयं नमामो वयं पर्वते सागरे वासमे भूतले प्रस्तरे वागते पावनं संगमम् भव्यभूते कृतं संस्मरामो वयं भारतं भारतीयं नमामो वयं वीरता यत्र जन्माश्रिता संगता संस्कृति मानवी या कृता वागता दैव सम्मानितं पावनं संपदं भारतं भारतीयं नमामो वयं पूर्णिमा चंद्रिका चित्त संबोधिका भाव संवर्धिका चास्ति रागात्मिका चंचला चुंबितं पावनं प्रांगणं भारतं भारतीयं नमामो वयं। नमो नमः। धन्यवाद। अस्तु धन्यवाद बहुशोभनम्। अस्मिन्नेव क्रमे अहं पुनः संस्कृतगीताय अनुराधा कात्यायन महोदयायै निवेदयामि कृपया संस्कृतगीतं श्रीकृष्णगीतम् अस्ति प्रस्तौतु इति। हरि ओम। सर्वेभ्यो नमो नमः। मम नाम अनुराधा कात्यायन। अहं दीपमाला महोदया कक्षायाः छात्रा अस्मि। ब्रज जन प्रियतम बाल मुकुंदम राधारमणं हरे हरे राधारमणं हरे हरे केसर तिलकं कृष्णवर्णं केसर तिलकं कृष्णवर्णं राधारमणं हरे हरे राधारमणं हरे हरे ब्रज जन प्रियतम बाल मुकुंदं राधारमणं हरे हरे राधारमणं हरे हरे राजत वनमालं रूपरसालं राजत वनमालं रूपरसालं राधारमणं हरे हरे राधारमणं
हरे हरे वेणुकृतनादम् आनन्दम् अपारम् राधारमणम् हरे हरे राधारमणम् हरे हरे। धन्यवाद महोदय। अस्तु, धन्यवादः, बहु शोभनम्। अस्मिन्नेव क्रमे अहं गीता श्लोक वाचनाय कदम्बनी महोदयं निवेदयामि। कृपया कदम्बनी महोदय गीता श्लोक वाचनं करोतु। सर्वेभ्यो नमो नमः। मम नाम कादम्बिनी। अहं गीता श्लोकं वाचनं करोमि। ॐ नमो भगवते वासुदेवाय। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्रदं प्रसुतस्तस्य शाखा गुणा प्रवृद्धा विषया प्रवाह्य अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्य लोके न रूपमस्ति तथोपलभ्यते नन्तो न चानेन न च सम्प्रतिष्ठ अश्वत्थमेनं सुविरूढमूलम् अशङ्गशस्त्रेण दृढेन छित्त्वा। धन्यवाद महोदय। अस्तु, धन्यवादः, बहु शोभनं, बहुत्तमम्। अस्तु, पर्याप्तम्। अग्रे मीना महोदयं निवेदयामि, कृपया महोदयां निवेदयामि। धन्यवादाः भगिनी, बहुशः धन्यवादाः। इदानीम् अस्मिन्नेव क्रमे अहं महेन्द्र भ्रातरम् आह्वयामि। कृपया स्वछात्रान् आह्वयन्तु इति महेन्द्र भ्रातरम्। सादरं धन्यवादाः भगिनी। तो सर्वप्रथममस्ति मम कक्षातः श्लोकवाचनाय 15 अध्यायस्य श्लोकवाचनाय संध्या येवलेकर भगिनी। संध्या भगिनी। हाँ, यस, नमो नमः। मम नाम संध्या। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा। नमो नमः। धन्यवादः। शोभनं भगिनी, उत्तमम्। अग्रे अस्ति अस्मिन्नेव क्रमे अस्माकं मम कक्षायाः लघवी छात्रा वैभवी। श्री परमात्मा श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यापि
मनुष्यमनो ये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते युक्ततमां ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं संग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषां व्यक्तासक्तचेतसाम् अव्यक्तं देहवद्भिरपाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येष्वयोगेन मां ध्यायन्त्युपासते तेषामहं समत्वर्ता मृत्युसंसारसागरात् तमामि न चिरात् पार्थ नय्यम्पीषितचेतसां मय्येव मनः दत्स्व मयि बुद्धिर्निवेशय निवशिष्यसि मय्येव अतौ संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय धन्यवादः बहु शोभनम् उत्तमं बहु शोभनम् अस्मिन्नेव क्रमे अग्रे अस्ति श्लोकवाचनाय विद्या महानुभाव भगिनी नमो नमः महोदय। श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। तं तथा संजयवाच तं तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे विषमे समुपस्थितं। बोलिए महोदय। अंतर्जालीय समस्या समागता अस्ति कदाचित्, तो ईशा भगिनी तावत् आगच्छति। चिन्ता नास्ति, तर्हि अग्रे सरामः, प्रतीक्षां न कुर्मः। अस्मिन्नेव क्रमे वाचनं कर्तुमहं शारदा भगिनीं निवेदयामि। शारदा रमण। नमो नमः। भगिनी चलचित्रमुद्घाट्य चलचित्रमुद्घाट्य वक्तव्यं महोदय। ओके, इज इट ओके? स्वजन हृदय सरोवर विकसित सरसी रुग मृद चरणा गंभीर गमन करुणायत नयना कलाधर शीतल वदना ललित विलास ललाट विलासित गोपी चंदन तिलका जय जय कलिमल हरणा जय हरि नाम वितरणा जय हितकर मृदु वचना हेम शैल समधीर उदारा करुणा बारा वारा जय श्री माधुरी रमणा जय श्री माधुरी रमणा जय श्री माधुरी रमणा। मंगलम भगवान विष्णु मंगलम मधुसूदनः मंगलम पुंडरीकाक्ष मंगलम गरुडध्वजः। धन्यवाद महोदय। अधुना अन्ते अस्ति कमल किशोर लोहानी महोदय श्लोकवाचनाय। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य
तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। धन्यवाद महोदय। अस्तु शोभनं। महोदयस्य विषये एका वार्तामहं वक्तुम् इच्छामि। महोदयः सैनिकः अस्ति, अवकाशः तो न मिलति, परञ्च स्वकीय यदा दायित्वं भवति तत्र भूत्वा अपि कक्षायां समागच्छति, सम्यक् रूपेण संस्कृतसम्भाषणमपि ज्ञातुं तत्परः भवति। तर्हि महोदयस्य कृते विशेषरूपेण धन्यवादाः। तो मम कक्षातः सर्वासां प्रस्तुतयः सम्पादिताः। महेंद्र जी क्षम्यताम्। अग्रे अहं सञ्चालिका महोदयां निवेदयामि, कार्यक्रमः अग्रे सारयतु। धन्यवादाः, बहुशः धन्यवादाः। सर्वेषां प्रस्तुतयः बहु उत्तमाः, शोभनाः जातम्। इदानीं अहं स्वकक्षायाः प्रतिभागिनः ये सन्ति, मम कक्षायाः प्रतिभागिनः सन्ति, तान् सर्वान् अहम् आह्वयामि। प्रथमं श्रीमद्भगवद्गीता आधारित श्लोकवाचनाय अहं शोभा भगिनीम् आह्वयामि, कृपया आगच्छन्तु। अमूल के दूध प्रस्तौतु। ओम श्री परमात्मने नमः। ओम श्री गुरुभ्यो नमः। अहं मीना महोदया छात्रा अस्मि। श्रीमद् भगवद्गीतायाः भक्तियोगो नाम 12अध्यायः। इदानीं प्रथम श्लोकत्रयम् अहं वदामि। अर्जुन उवाच एवं सततयुक्ताये भक्ता स्वं पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये माम् नित्ययुक्ता उपासते श्रद्धया परयोपेत ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूढस्थमचलं ध्रुवम्। धन्यवादः सर्वेभ्यः। धन्यवादः। धन्यवादाः भगिन्यैः, बहु बहु धन्यवादाः। अस्मिन् क्रमे अहं मदन भगिनीम् आह्वयामि, आगच्छन्तु। कृपया मदन भगिनी स्वप्रस्तुतिं प्रस्तौतु। अस्मिता कप्रे नाम अस्ति। अहं मदन भगिनी एव वदामि। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः। श्री भगवान उवाच सुभाषित गीता अभयं सत्त्वसंसिद्धिर् ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा त्यागः शान्तिरपैशुनम् दयाभूतेष्वलोलुप्त्वम् मार्दवम् हीरचापलम् तेजस्यमाधुतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत। नमो नमः महोदयः।
अस्तु तावत् अहं समयः न्यूनः अस्ति अतः तावत् अहं पल्लवी भगिनीम् आह्वयामि। भगिनी आगत्य हास्यकणिकां प्रस्तौतु। पल्लवी भगिनी। सर्वेभ्यो नमो नमः। अहं पल्लवी राहुल एल्वे अस्मि। अहं कल्याण नगरे महाराष्ट्र राज्ये निवसामि। अद्य अहं सर्वेषां कृते हास्यकणिकां श्रावयामि। उद्यानस्य द्वारे फलकम् आसीत्, उद्याने विहारः निःशुल्क इति। एतत् पठित्वा सन्तुष्टः कश्चन कृपणः उद्यानम् उपसर्प्य अन्तः गन्तुम् उद्युक्तः। तदा उद्यानपालकः तस्य प्रवेशं निवारयन् उक्तवान्, 1 रूप्यकं दातव्यं भवता प्रवेशार्थम् इति। निःशुल्कः विहार इति खलु फलके लिखितम् अस्ति इति उक्तवान् कृपणः। तदा उद्यानपालकः शान्तस्वरेण एव उक्तवान्, अन्तः विहारः निःशुल्कः एव, किन्तु प्रवेशः सशुल्क इति। विस्मरणशीलः प्राध्यापकः मित्रं पृष्टवान्, अहं किं विस्मरणशीलः? मित्रेण उक्तं, न, सर्वथा न। प्राध्यापकः पुनः पृष्टवान्, किन्तु केचन मया पृष्टस्य एतस्य एव प्रश्नस्य उत्तररूपेण आम् इति वदन्ति किल, किमर्थम्? ते न जानन्ति यत् भवान् सर्वदा एतम् एवं प्रश्नं पृच्छति इति। धन्यवादः। साधुवादाः भगिनी, बहुशः धन्यवादाः। इदानीं हर्षदा भगिनी आगच्छति वा? आं महोदय, धन्यवादः। अहं गीतायाः श्लोकम् उच्चारयामि। अनन्यश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान् अन्यानि संयाति नवानि देहि। यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्ममः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते संगोऽस्त्वकर्मणि। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्ति उपवृतम् अश्नामि प्रयतात्मनः। नमो नमः। धन्यवादः महोदयाय। धन्यवादाः, बहुशः धन्यवादाः। इदानीम् अस्मिन्नेव क्रमे संस्कृतगीतनिमित्तम् अहं सर्वप्रथमं निर्मला शेट्टी भगिनीम् आह्वयामि। आगच्छन्तु, संस्कृतगीतं प्रस्तौतु। नमो नमः महोदय, सर्वेभ्यो नमो नमः। अहं मीना महोदयाः छात्रा अस्मि। प्रियं भारत महोदय। प्रकृत्या सुरम्यं विशालं प्रकामं चरितारहारैः ललमं निकामं हिमद्रिल्ललाटे पदे चैव सिन्धोः प्रियं भारतं सर्वथा दर्शनीयम्। जनानां निदानं दरयं प्रदानम् इदं भारतं देवलोकेन तुल्यम्।
यशो यस्य शुभ्रं विदेशेषु गीतं प्रियं भारतं सदा पूजनीयम्। अनेके प्रदेशाः अनेके च वेशाः अनेकानि रूपाणि भाषा अनेकाः परं यत्र सर्वं वयं भारतीयाः प्रियं भारतं सदा रक्षणीयम्। वयं भारतीयाः स्वदेशं नमामः परं धर्ममेकं सदा मानयामः। तदर्थं धनं जीवनं चार्पयामः प्रियं भारतं मे सदा वन्दनीयम्। प्रकृत्य सुरम्यं विशालं प्रकामं सरितारहारैः प्रलमं निकामम्। धन्यवाद महोदय, सर्वोभ्यो नमः। धन्यवादाः भगिन्यै, बहुशः धन्यवादाः। नमो नमः सर्वेभ्यः। तेनाली राम धारावाहिकेन प्रेरिता आवाम् अद्यतन हास्यनाटिका प्रदर्शयितुम् इच्छावः, यस्मिन् मातुः मौनव्रतमस्ति तथा च केवलं तस्याः स्नुषा एव स्वश्मश्रुः साङ्केतिक भाषाम् अवगन्तुं समर्था अस्ति। अद्य प्रातःकाले रामस्य पत्नी शारदा चायेन सह बहवः गुलिका आनीतवती। आर्य आर्य चायेन सह एकं काल्पोलं खादतु। परन्तु मम तु ज्वरः नास्ति, किमर्थं ददाति मह्यं गुलिका? अहं न ददामि, माता दत्तवती। माता वदति यत् रामस्य कृते एकं गुलित्वा नीत्वा तस्यं ददातु, अतः अहम् आनीतवती। तर्हि भवान् डाइजीनं स्वीकरोतु। शृणोतु शृणोतु भो, माम् अल्पितमपि नास्ति। तर्हि भवान् पुदीनहर स्वीकरोतु। शृणोतु पुनः, मम उदरमपि सम्यक् अस्ति। भवतः हस्तयोः पादयोः च पीडाम् अस्ति, अतः भवान् कॉर्नफ्लेक्स स्वीकरोतु। भवतः हस्तयोः पादयोः च पीडा सम्यक् भविष्यति। अहं न करिष्यामि, मम हस्तयोः पादयोः पीडा अपि नास्ति, अहं पूर्णरूपेण सम्यक् अस्मि। किमर्थं भवती मां विना कारणेन गुलिकां ददाति? भवतः समीपे काचित् अवदेशः नास्ति। अद्य जन्माष्टमी पर्वः अस्ति, अतः भवान् इदानीम् उत्थाय समस्त सम्मार्जनं कार्यं च करोतु। अहं न करिष्यामि। भवती किमर्थं न कर्तुं शक्नोति? माता किमर्थं दण्डः दर्शयति? माता किमर्थं दण्डः दर्शयति? माता वदति यत् रामा कार्यं न करिष्यति, तः अहं दण्डेन ताडिष्यामि। करोतु कार्यं, करोतु कार्यं। अहं करिष्यामि। अधुना आर्य कार्यं करिष्यति। धन्यवादः सर्वेभ्यः। जयतु संस्कृतं, जयतु भारतं, वदतु संस्कृतं, प्रसारयतु संस्कृतं। बहु सुन्दरं, बहु ज्ञानदा। आम् अस्मि। अस्तु, स्वप्रस्तुतिं करोतु। अहं भगवद्गीतायाः श्लोकान् गायामि। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखाम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते
नान्तो न चादीर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा। धन्यवादः। धन्यवादाः, बहुशः धन्यवादाः। सर्वे छात्राः, सर्वे प्रतिभागिनः बहु सम्यक्तया स्वप्रस्तुतिं प्रस्तुतवन्तः। इदानीम् अहं सर्वेषां धन्यवाद ज्ञापनाय अहं स्वप्रशिक्षिकाम् अनीता वर्मा भगिनीम् आह्वयामि। कृपया आगत्य सर्वेषाम् आगतानां धन्यवादं आचरन्तु इति। मम नाम न आवाहयति सुशीला राव भगिनी वा? अस्तु अस्तु, तर्हि भवती स्वप्रस्तुतिं प्रस्तौतु प्रथमं। सुशीला भगिनी। धन्यवादाः महोदय। अहं सुशीला राव, अहं मीना महोदयायाः छात्रा अस्मि। अहं केरलराज्ये वसामि। प्रकृत्या सुरम्यं विशालं प्रकामं सरितारहारैललालं निकामं हिमाद्रिं ललाटे पते चैव सिन्धु प्रियं भारतं तत् सदा दर्शनीयं प्रियं भारतं तत् सदा दर्शनीयम्। धनानां निधानं धरायां प्रधानम् इदं भारतं देव लोकेन तुल्यं यशो यस्य शुभ्रं विदेशेषु गीतं प्रियं भारतं तत् सदा पूजनीयं प्रियं भारतं तत् सदा पूजनीयम्। अनेके प्रदेशा अनेके च वेषा अनेकानि रूपाणि भाषानेका परं यत्र सर्वे वयं भारतीया प्रियं भारतं तत् सदा रक्षणीयं प्रियं भारतं तत् सदा रक्षणीयम्। सुधीराजनायत्र युद्धेषु वीराः शरीरार्पणेनापि रक्षन्ति देशं स्वधर्मानुरक्ता सुशीलाश्च नार्या प्रियं भारतं तत् सदा श्लाघनीयं प्रियं भारतं तत् सदा श्लाघनीयम्। वयं भारतीया स्वभूमिं नमामः परं धर्ममेकं सदा मानयामः यदर्थं धनं जीवनं चार्पयामः प्रियं भारतं तत् सदा वन्दनीयं प्रियं भारतं तत् सदा वन्दनीयम्। धन्यवादाः। जयतु भारतं, जयतु संस्कृतम्। धन्यवादाः भगिनी, बहुशः धन्यवादाः। इदानीं वयं यथा अत्र सर्वे प्रतिभागिनः बहु परिश्रमेण स्वस्य प्रतिभां प्रस्तुतवन्तः। इदानीं सर्वेषाम् एका मनसि इच्छा भवति यत् मम परिणामः कः अभवत्, अहं कुत्र अस्मि, कथं मम प्रस्तुतिः जाता इत्यादि विषयाः मनसि चलन्तः सन्ति। अतः तदर्थमेव अस्माकं प्रशिक्षिका भगिनी डॉक्टर श्वेता बरनवाल अत्र समुपस्थिता अस्ति। अहं तां
निवेदयामि भगिनी आगत्य कृपया सर्वेषां जिज्ञासायाः समाधानं करोतु, सर्वेषां निर्णयं प्रस्तौतु इति। डॉक्टर श्वेता भगिनी। पूर्वं तु धन्यवादः महोदयायै। भवन्तः एवं चिन्तितवन्तः यत् अहं निर्णायकपदेन भवितुं शक्नोमि, एतदर्थं भवन्तः चितवन्तः, तस्य कृते भवद्भ्यः धन्यवादः। ॐ भजे वसन्तं नवनीतचौरं गोपाङ्गनानां च दुकूलचौरम् अनेकजन्मार्जितपापचौरं चौराग्रगण्यं पुरुषं नमामि। ॐ परमात्मने नमः। भवन्तः सर्वे बहु सम्यक्तया सज्जतां कृतवन्तः। सम्यक्तया बहवः जनाः सम्यक्तया श्लोकान् उक्तवन्तः। यदि सर्वे सम्यक्तया उक्तवन्तः चेत् तेषु प्रथमः कः इति वक्तुं तु मम सामर्थ्यं न अस्ति, तथापि अहं चिन्तयामि प्रथमे स्थाने केवलम् एकः एव भवेत् चेत् एतादृशी चिन्तनं न भवेत्। ये सम्यक्तया चलचित्रम् उद्घाटितवन्तः, उच्चारणमपि सम्यक् कृतवन्तः, पुनः कण्ठस्थी अपि कृतवन्तः, तेषां प्रस्तुतिः अपि सम्यक् आसीत्, स्वरः अपि सम्यक् आसीत्, तादृशः ये जनाः आसन् ते सर्वे प्रथमस्तरीयाः एव सन्ति, प्रथमं स्थानम् एव प्राप्तवन्तः। तेषु कानिचित् नामानि अहं वदामि, यान् अहं तथा तु सामर्थ्यं न भवति, किन्तु तथापि मम दृष्ट्या गीतानि भवत्सु अनीता महोदयायाः, दीपमाला महोदयाः, महेन्द्र मिश्र महोदयस्य, पुनः मीना महोदयायाः कक्षायाः गीतप्रतियोगितायां ये प्रतिभागिनः आसन् तेषु रञ्जु महोदय, सत्या महोदय, शिवम महोदयः, निर्मला महोदय, सुशीला महोदय इति आसन्। तेषु मम दृष्ट्या सत्या महोदय प्रथमं स्थानं लब्धवती, पुनः रञ्जु महोदय द्वितीयं स्थानम्, अनुराधा महोदय अपि अस्ति महोदय। आमाम्, अनुराधा महोदय, अनुराधा महोदय, पुनः रञ्जु महोदय द्वितीये स्थाने। तृतीयं स्थानमस्ति शिवम महोदयस्य, सुशीला महोदयायाः। निर्मला महोदय अस्ति, किन्तु एवं न चिन्तनीयं यत् मम कश्चित् स्थानं नास्ति। भवती अपि सम्यक् गीतवती, किन्तु यः अस्माकं मानदण्डः अस्ति तेन आधारेण अस्माकं स्वरः, उच्चारणं कथं वयं गायामः, शब्दानां कथम् उच्चारणं कुर्मः एतदपि पश्यामः चेत् भवती अपि बहु सम्यक् गीतवती। तत्र उत्साहस्य न्यूनता न भवेत्। पुनः श्लोकगाने भवन्तः सर्वे तु कण्ठस्थी कृतवन्तः, किन्तु तेषु प्रथमस्थानेषु अत्र 4 नामानि सन्ति। अरुन्धती महोदय, अनुराधा महोदय, शोभा महोदय, अस्मिता महोदय, एतेषां 4 नामानि श्लोकगाने प्रथमे स्थाने वर्तन्ते। पुनः द्वितीये स्थाने विद्या, अनिता महोदयायाः कक्षातः विद्या महोदय, कादम्बिनी, दीपमाला महोदयायाः कक्षातः, महेन्द्र मिश्र महोदयस्य कक्षातः वैभवी, शारदा, पुनः मीना महोदयायाः कक्षातः मोक्षदा। एतेषां नामानि प्रथमस्तरे अस्ति। पुनः द्वितीयस्तरे पश्यामः चेत् अरुन्धती महोदय, अनुराधा, शोभा, अस्मिता। तृतीयस्तरे यदि श्लोक प्रतियोगितायां पश्यामः चेत् संध्या, कमलकिशोर महोदय, हर्षदा। आशुभाषणे एकमेव नाम प्राप्तवती। एका उक्ति अस्ति,
देवदत्तस्य एकः पुत्रः सः एव ज्येष्ठः सः एव वरिष्ठः चेत् तत्र तु वक्तुं शक्नुमः एव न यदि एकः प्रतियोगी अस्ति चेत् सः एव विजेता। तत्र एकमेव नाम अस्ति सञ्जीवनी। पुनः हास्यकणिकायाम् अनिता महोदयायाः कक्षातः अलका महोदय, मीना महोदयायाः कक्षातः पल्लवी, पुनः प्रिया विदुषी च। वयं हास्यकणिकां पश्यामः चेत् हास्यकणिकायां न्यूनः कालः योजयति, तस्मात् अधिकं यद् भवति तत् अङ्कः अपि भवितुं शक्नोति। हास्यकणिकां विहाय यदि कुर्मः चेत् तथा तु न भवति, किन्तु बृहत् भवति। हास्यकणिकायाः तादृशी स्वरूपं न भवति, प्रदर्शनं न भवति। हास्यकणिका श्रवणस्य विषयः भवति, तद् भवति श्रव्यकाव्यं दृश्यकाव्यं। तो हास्यकणिका श्रव्यकाव्ये आगच्छति। अस्तु, तेन आधारेण पल्लवी महोदय प्रथमे स्थाने अस्ति, द्वितीये स्थाने अलका महोदय, प्रिया विदुषी च तृतीये स्थाने। अस्तु, एतावत् उक्त्वा एव अहं स्व वाक् विरम। भगिनी, एतेषां कृते किञ्चित् भवती उत्साहवर्धनाय किमपि वदतु, यतोहि अग्रे ते प्रतिभागं यदा करिष्यन्ति तदर्थम्। उत्तमं। भवन्तः यदा प्रतिभागं करिष्यन्ति तदा तु पूर्वसज्जा, भवन्तः तु सिद्धाः एव सन्ति। भवतां ये प्रशिक्षकाः सन्ति ते तु भवतामपि इतोधिकाः सुसज्जिताः सन्ति। तथापि यदा वयं संस्कृतं पठामः तदा किं चिन्तयामः? मम स्वरः सम्यक् नास्ति, अहं प्रतिभागं न करोमि, अहं गीतं न गायामि, अहं श्लोकं न गायामि, एतादृशी केषां चिन्तनम् अस्ति भवत्सु। एकवारं ते सर्वे हस्तम् उत्तोलयितुं शक्नुवन्ति। मम स्वरः सम्यक् नास्ति, अतः अहं प्रतिभागं न करोमि। अस्ति वा एतादृशी भावना आगच्छति केषांचित् मनसि? आगच्छति अथवा न आगच्छति? पूर्वं तु अयमेव प्रश्नः। आगच्छति न आगच्छति महोदय। आगच्छति। तो भवन्तः हस्तम् उत्तोलयितुं शक्नुवन्ति, तत्र रेजिंग हैंड विकल्पः अस्ति। पश्यतु, मीना महोदयायाः स्वरः बहु सम्यक् अस्ति, मीना महोदया प्रतिभागं गृह्णाति। मम स्वरः सम्यक् नास्ति चेत् मीना महोदयं दृष्ट्वा अहं प्रतिभागम् एव न करिष्यामि। एषा आगतवती, एषा सम्यक् वदति, एषा सुन्दर किमस्ति सुष्ठु स्वरेण गायति चेत् अहं न गमिष्यामि, सा तु प्रथमा भविष्यति एव। संस्कृतं स्वरः संस्कृते द्वितीये स्थाने आगच्छति। प्रथमं स्थानं भवति शुद्धतायाः। वयं गायामः, श्लोकः अस्ति चेत् गायामः, किन्तु प्रथमः प्रकल्पः गीतं नास्ति। प्रथमः प्रकल्पः अस्ति शुद्ध गानम् अथवा शुद्ध पाठनम्। यदि भवन्तः सर्वे शुद्धं पठन्ति, शुद्धं वदन्ति चेत् तावत् पर्याप्तम् अस्ति। स्वरः अपि अस्ति चेत् हिंदी भाषायां जनाः वदन्ति सोने पे सुहागा, तद्भवति। तो स्वरः नास्ति चेत् तदापि भवन्तः गीतायाः पारायणं प्रतिदिनं कर्तुं शक्नुवन्ति। यथा अहं तु प्रतिदिनं करोमि। प्रतिदिनं 5 निमेष 10 निमेष, यदा कदा भवति एकादशी इत्यादिकं भवति चेत् 1 होरापर्यन्तं प्रतिदिनं मम जीवने अस्ति एकम्। अहम् 1 होरापर्यन्तं गीतापाठं करोमि एव, अथवा अधिकं न करोमि चेत् श्लोकद्वयं तु प्रतिदिनं येन केनपि प्रकारेण। तो भवन्तः स्वजीवने एतद् स्थापयन्तु। एकदिवसस्य उत्सवः तु नास्ति। अस्तु, अद्य उत्सवः अस्ति, अद्य अहं श्रीकृष्णस्य पूजां करोमि, अनन्तरं किमस्ति, जन्माष्टमी गमिष्यति चेत् कृष्णः कः जानामि एव न। तो उत्सवः आगच्छति, तत्र तु विशिष्टता भवति, किन्तु यद् अस्माकं जीवने प्रतिदिनं भवति तस्यैव महत्त्वं भवति। संस्कृतम् एकं सत्रम् अहं करोमि संस्कृतस्य, पुनः एकं सत्रं कृतवती, अहम् उत्तमान् अङ्कान् प्राप्तवती चेत् पर्याप्तं। गमिष्यामि, पुनः न पठिष्यामि, न अन्यान् बोधयिष्यामि, न कक्षायाः विषये वदिष्यामि। कक्षायाः विषये किमर्थं न वदिष्यामि? अहं तु संस्कृतं ज्ञातवती, सा संस्कृतं न जानीयात् अथवा सा संस्कृतं न जानीयात्, सा अपि ज्ञास्यति चेत्
मम सदृशः भविष्यति विद्वान् अथवा विदुषी अतः अहम् अन्यान् न वदिष्यामि एतादृशी अपि भावना भवति मनुष्येषु। तो तादृशमत्र प्रतियोगिता नास्ति। भवन्तः ज्ञातवन्तः संस्थानस्य विषये योजनायाः विषये चेत् भवन्तः अन्यान् अपि बोधयितुं शक्नुवन्ति। पुनः भवन्तः प्रतिदिनं स्वजीवने न अधिकं किमपि कर्तुं शक्नुवन्ति चेत् गीतायाः पारायणं श्लोकद्वयं न समयः अस्ति चेत् एकं श्लोकं प्रतिदिनं पठन्तु। केवलम् एकं श्लोकं पठन्तु, एकं श्लोकं कण्ठस्थीकुर्वन्तु, तावदेव। अस्तु। तो अग्रिमचक्रे यदा वयं मेलिष्यामः, यदा किमपि विशिष्टम् आयोजितं भविष्यति, तदा अहं चिन्तयामि अहं भवस्तु इतोपि वर्धनं द्रष्टुं शक्ष्यामि। अस्तु। तो अग्रिम सत्रपर्यन्तम् इदानीम् अहम् एतत् सत्रं मीना महोदयाय समर्पयामि। महोदय, धन्यवादः अवसरं प्रदत्ताय। धन्यवादाः भगिन्याः, बहुशः धन्यवादाः। भगिन्याः मार्गदर्शनेन वयं सर्वे गद्गदाः अभवन्। वयं भगिन्याः मार्गदर्शनं प्राप्य पाथेयरूपेण स्वीकृत्य गमिष्यामः। इदानीं धन्यवादनिमित्तम् अवसरः अस्ति। तदर्थम् अहं प्रशिक्षिका अनीता भगिनीम् आह्वयामि। आगच्छन्तु, सर्वेषाम् आगतानां धन्यवादं प्रस्तौतु इति। धन्यवादः भगिनी। अस्तु। श्रेयसे कर्मण्यभिरतः संसिद्धिं लभते नरः। वासुदेवाय नमः। जन्माष्टम्याः हार्दाः शुभकामनाः। उत्तर प्रदेश संस्कृत संस्थान लखनऊ द्वारा संचालितस्य संस्कृत शिक्षण कक्षायां प्रतियोगिता इदम् अद्य संस्कृत प्रतियोगिता आसीत्। अस्मिन् सत्रे अद्य संस्कृत प्रतियोगिता आसीत्। अस्मिन् कक्षाणां माध्यमेन संस्कृत प्रतियोगिताः ध्वनि आयाति न? हरि ओम्। कक्षाणां माध्यमेन संस्कृत प्रतियोगिताः समाचर्यन्ते। तस्य अन्तर्गते आयोजिते अस्यां प्रतियोगितायां भवतां सर्वेषामपि धन्यवादं विज्ञापयामि। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विदुषी डॉक्टर श्वेता बरनवाल महोदया अस्मन् मध्ये निर्णायिकारूपेण समागता अस्ति। अहम् इमां महोदयानां प्रति बहुशः धन्यवादम् आभारं च प्रकटयामि। अनन्तरम् अस्मत् संरक्षकेभ्यः, मान्यनिदेशकेभ्यः, विनय श्रीवास्तव महोदयेभ्यः हार्दं स्वागतं विज्ञापयामि। संस्थानेन सञ्चालितायाः समग्र सम्भाषणयोजनायाः यः पर्यवेक्षकं करोति तस्मै योजना सर्वेक्षकाय भगवान सिंह चौहान वर्याय हार्दं धन्यवादं विज्ञापयामि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीष्ट कुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। अद्यतन या प्रतियोगिताः प्रचलति तस्य समन्वयकेन यः तस्य यः समन्वयन करोति तादृश समन्वयकेभ्यः श्री धीरज मैथाणी महोदयः, दिव्यरंजन महोदयः, सुश्री राधा शर्मा इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सह कृतवद्भ्याम् इति एतेभ्यां धन्यवादम् अपि विज्ञापयामि। कार्यक्रमे ये स्वप्रस्तुतिं प्रस्तुतवन्तः तेषामपि तथा च अन्ये सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि।
पौन्याः पुण्येन पुनरेकवारं सर्वेभ्यः धन्यवादाः नमामि। धन्यवादाः। या भगिनी सर्वेषां कृते धन्यवादं कृतवती, अहं तासां कृते अपि धन्यवादं व्यवहरामि। बहुशः धन्यवादाः भगिन्याः कृते। इदानीं वयं कार्यक्रमस्य अन्त्यं प्राप्तवन्तः। इदानीम् अहं शान्तिमन्त्राय अस्माकं भ्राता श्री विष्णुपाठक महोदयं निवेदयामि। आगच्छन्तु, शान्तिमन्त्रं कुर्वन्तु इति। अधः नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा, छल छल कल कल प्रवहतु दिश दिश पावन संस्कृत धारा, पावन संस्कृत धारा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, ते भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ शान्ति शान्ति शान्तिः। हरि ओम।